ॐ नमो भगवते वासुदेवाय। अथ श्रीनारायणकवचम्। ॐ नमः पादयोः। ॐ नमः जानुनोः। ॐ नमः ऊर्वोः। ॐ नमः उदरे। ॐ नमः हृदि। ॐ नमः उरसि। ॐ नमः मुखे। ॐ नमः शिरसि। ॐ नमः दक्षिणतर्जन्याम्। ॐ नमः दक्षिणमध्यमायाम्। ॐ नमः दक्षिणानामिकायाम्। ॐ नमः दक्षिणकनिष्ठिकायाम्। ॐ नमः वामकनिष्ठिकायाम्। ॐ नमः वामानामिकायाम्। ॐ नमः वाममध्यमायाम्। ॐ नमः वामतर्जन्याम्। ॐ नमः दक्षिणाङ्गुष्ठोर्ध्वपर्वणि। ॐ नमः दक्षिणाङ्गुष्ठाधपर्वणि। ॐ नमः वामाङ्गुष्ठोर्ध्वपर्वणि। ॐ नमः वामाङ्गुष्ठाधपर्वणि। ॐ नमः हृदये। ॐ नमः मूर्धनि। ॐ नमः भ्रुवोर्मध्ये। ॐ नमः शिखायाम्। ॐ नमः नेत्रयोः। ॐ नमः सर्वसन्धिषु। ॐ अस्त्राय फट् आग्नेय्याम्। ॐ अस्त्राय फट् दक्षिणस्याम्। ॐ अस्त्राय फट् नैऋत्ये। ॐ अस्त्राय फट् प्रतीच्याम्। ॐ अस्त्राय फट् वायव्ये। ॐ अस्त्राय फट् उदीच्याम्। ॐ अस्त्राय फट् ऐशान्याम्। ॐ अस्त्राय फट् ऊर्ध्वायाम्। ॐ अस्त्राय फट् अधरायाम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्म नारायणात्मकं यथा तथा येन शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतपुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माह तदिहैकमना शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरुर्वोरुदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा। करन्यासं ततः कुर्याद्द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि षकारन्तु भ्रुवोर्मध्येणकारं शिखया दिशेत्। वेकारं नेत्रयोर्योन्यान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः स विसर्गं फडन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति। आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान्मम सर्वरक्षान्यस्ताङ्घ्रिपद्मपतगेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापपाशान् दधानोष्टगुणोष्टबाहुः। जले सुमां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनो व्यात्रिविक्रमख्येवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः।
विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पस्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान्नारायणः पातु नरश्चहासात् दत्तस्त्वयोगादथ योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाद्धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मान्निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्ताद्बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधाद्बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कलेः कालमलात् प्रपातु धर्मावनायोरुकृतावतारः माङ्केशवो गदया प्रातरव्याद्गोविन्द आसङ्गवमात्तवेणुः नारायणप्राह्ण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्णे मधुहोग्रधन्वा सायन्त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईश प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमिभ्रमत्समन्ताद्भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वातसखो हुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्ढिजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमातृपिशाच विप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरैर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारिसैन्यमीश प्रयुक्तो मम छिन्धि छिन्धि चक्षुंषि चर्मण्षतचन्द्रछादयद्विषामघोनांहरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत्केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भगवन्नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयप्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयप्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनस्वनामभिः सर्वापद्भ्यो हरेर्नामरूपयानायुधानि नः बुद्धीन्द्रियमनःप्राणान् पान्तु पार्षदभूषणा यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्याधक्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः
विदिक्षुदिक्षूर्ध्वमधः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजा मघवन्निदमाख्यातं वर्मनारायणात्मकं विजिष्यस्यञ्जसा येन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद्भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गञ्जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचनादस्थीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात्काले यो धारयति चादृतः तन्नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाक्षतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। ॐ श्रीनारायणकवचं श्रीनारायणार्पणमस्तु। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनिर्मोचित आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नारायणपरा वेदा देवा नारायणाङ्गजा नारायणपरा लोका नारायणपरा मखा नारायणपरो योगो नारायणपरन्तपः नारायणपरं ज्ञानं नारायणपरा गतिः।